ॐ वयगुं सोमबरते तव मनस्तनूखु बिभ्रतः प्रजावन्तः सचेमहि एखतेरुदरभागः सहस्वसराम्बिकयाताञ्जुखसवसवाहैखते रुदरभाग आखुस्ते पशुः अवरुदरमादिमह्यवदेवन्त्रयम्बकं यथा नो वस्यसस्करद्यथा नः श्रेयसस्करद्यथा नो व्यवसाययात भेखजमसिभेखजङ्गवेशवाय पुरुखा यभेखजं सुखं मेखाय मेखयै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्यो मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धना दितो मुक्षीयमामुतः एतत्ते रुदरावशन्ते न परमुजवतोति अवततदन्नवापिनाकावसः कृत्तिवास अहिगुंसन्नः शिवोतिः त्रायुखं जमदग्नेः कस्यपस्य त्रायुखं यद्ये वेकुत्र्यायुखं तन्नो अस्तु त्रायुखं शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहिगुंसेः निवर्तयाम्यायुखेन्नाद्या यपरजननाय रायसपोखाय सुपरजास्तवाय सुवीर्याय हरे ॐ।